अथ सप्तदशोऽध्यायः। राजोवाच नागालयं रमणकं कस्मात् तत्याजकालियः कृतं किं वा सुपर्णस्य तेनैकेन समञ्जसम्। श्रीशुक उवाच उपहार्यैः सर्पजनैर्मासि मासी हयो बलिः वानस्पत्यो महाबाहो नागानां प्राङ्निरूपितः स्वं स्वं भागं प्रयच्छन्ति नागाः पर्वणि पर्वणि गोपीथायात्मनः सर्वे सुपर्णाय महात्मने विषवीर्यमदाविष्टः काद्रवेयस्तु कालियः कदर्थीकृत्य गरुडं स्वयं तम्बुभुजे बलिं तच्छ्रुत्वा कुपितो राजन् भगवान् भगवत्प्रियः विजिघांसुर्महावेगः कालियं समुपाद्रवत् तमापतन्तं तरसा विषायुधः प्रत्यभ्ययादुच्छ्रितनैकमस्तकः दद्भिः सुपर्णं व्यदशद्ददायुधः करालजिह्वोच्छ्वसितोऽग्रलोचनः तं तार्क्ष्यपुत्रः स निरस्य मन्युमान् प्रचण्डवेगो मधुसूदनासनः पक्षेण सव्येन हिरण्यरोचिषा जघानकद्रुसुतमुग्रविक्रमः सुपर्णपक्षाभिहतः कालियोतीव विह्वलः ह्रदं विवेश कालिन्द्यास्तदगम्यं दुरासदं तत्रैकदा जलचरं गरुडो भक्ष्यमीप्सितं निवारितः सौभरिणा प्रसह्य क्षुधितो हरत् मीनान् सुदुःखितान् दृष्ट्वा दीनान् मीनपतौ हते कृपया सौभरिः प्राह तत्रत्यक्षेममाचरन् अत्र प्रविश्य गरुडो यदि मत्स्यान् सखादति सद्यः प्राणैर्वियुज्येत सत्यमेतद्ब्रवीम्यहं तं कालीयः परं वेद नान्यः कश्चन लेलिहः अवात्सिद्गरुडाद्भीतः कृष्णेन च विवासितः कृष्णं हृदाद्विनिष्क्रान्तं दिव्यस्रग्गन्धवाससं महामणिगणाकीर्णं जाम्बूनदपरिष्कृतम् उपलभ्योत्थिताः सर्वे लब्धप्राणा इवासवः प्रमोदनिभृतात्मानो गोपाः प्रीत्याभिरेभिरे यशोदारोहिणी नन्दो गोप्यो गोपाश्च कौरव कृष्णं समेत्य लब्धेः आसन् लब्धमनोरथाः रामश्चाच्युतमालिङ्ग्य जहासास्यानुभाववित् नगा गावो वृषावत्सालेभिरे परमां मुदं नन्दं विप्राः समागत्य गुरवः सकलत्रकाः ऊचुस्ते कालियग्रस्तो दिष्ट्या मुक्तस्तवात्मजः देहि दानं द्विजातीनां कृष्णनिर्मुक्तिहेतवे नन्दः प्रीतमनाराजन् गास्सुवर्णं तदादिशत् यशोदापि महाभागा नष्टलब्धप्रजा सती परिष्वज्याङ्कमारोप्य मुमोचाश्रुकलां मुहुः तां रात्रिं तत्र राजेन्द्र क्षुत्रुभ्यां श्रमकर्षिताः ऊषुर्व्रजौकसो गावः कालिन्द्या उपकूलतः तदा शुचिवनोद्भूतो दावाग्निः सर्वतो व्रजं सुप्तं निशीथ आवृत्य प्रदग्धूमुपचक्रमे तत उत्थाय सम्भ्रान्ता दह्यमाना व्रजौकसः कृष्णं ययुस्ते शरणं मायामनुजमीश्वरं कृष्ण कृष्ण महाभाग हे रामामितविक्रम एष घोरतमो वह्निस्तावकान् ग्रसते हिनः सुदुस्तरान्न स्वान् पाहि कालाग्ने सुहृदप्रभो न शक्नुमस्त्वच्चरणं सन्त्यक्तुमकुतो भयम् इत्थं स्वजनवैक्लव्यं निरीक्ष्य जगदीश्वरः तमग्निम् अपि बत्तीव्रमनन्तोऽनन्तशक्तिधृक् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे दावाग्निमोचनं नाम सप्तदशोऽध्यायः।